अथ त्रयोदशोऽध्यायः व्यासोवाच इत्युक्त्वा तौ महाबाहो दैत्यो भाष्कलदुर्मुखौ जग्मतोर्मददिग्धाङ्गौ सर्वशास्त्रस्त्रकोविदौ तौ गत्वा समरे देवी ऊचतोर्वचनं तदा दानवौ च मदोन्मत्तौ मेघगम्भीरया गिरा देवि देवाजिता येन महिषेण महात्मना वरयत्वं वरारोहे सर्वदैत्याधिपं नृपं सकृत्वा मानुषं रूपं सर्वलक्षणसंयुतम् भूषितं भूषणैर्दिव्यैः त्वामेष्यति रहः किल त्रैलोक्यविभवं कामं त्वमेष्यसि शुचिस्मिते महिषे परमं भावं कुरु कान्ते मनोगतं कृत्वा पतिं महावीरं संसारसुखमद्भुतम् त्वं प्राप्स्यसि पिकालायिपे योषितां खलु वाञ्छितं देव्युवाच जाल्मत्वं किं विजानासि नारीयं काममोहिता मन्दबुद्धिबलात्यर्थं भजेयं महेशं शठम् कुलशीलगुणैस्तुल्यं तं भजन्ति कुलस्त्रियः अधिकं रूपचातुर्य बुद्धिशीलक्षमादिभिः कानुकामातुरा नारी भजे च पशुरूपिणं पशूनामधमं नूनं महिषं देवरूपिणी गच्छतं महिषं तूर्णम् भूपं भाष्कलदुर्मुखौ भवदतं मद्वचो दैत्यं गजतुल्यं विषाणिनं पातालं गच्छ वाभ्येत्य सङ्ग्रामं कुरु वा मया रणे जाते सहस्राक्षो निर्भयस्याधिति ध्रुवम् हत्वाहं त्वां गमिष्यामि नान्यथा गमनं मम इत्थं ज्ञात्वा सुदुर्बुद्धे यथेच्छसि तथा कुरु मामनिर्जित्य भूभागे न स्थानं ते कदाचन भविष्यति चतुष्पाददिवि वा गिरिकन्दरे व्यासोवाच इत्युक्तौ तौ तया दैत्यौ कोपाकुले तलोचनौ धनुर्बाणधरौ वीरौ युद्धकामौ बभूवतुः कृत्वा सुविपुलं नादं देवी सा निर्भया स्थिता उभौ च चक्रतुस्तीव्राम् बाणवृष्टिं कुरोद्वः भगवत्यपि बाणौघान् मुमोच दानवौ प्रति कृत्वाति मधुरं नादं देवकार्यार्थसिद्धये तयोस्तु भाष्कलस्तोर्णं सम्मुखो भूतृणाङ्गणे दुर्मुखप्रेक्षकस्तत्र देवीमभिमुखस्थितः तयोर्युद्धमभूद्घोरं देवी भाष्कलयोस्तदा बाणासिपरिघाघातैर्भयदं मन्दचेतसां ततः क्रुद्धजगन्माता दृष्ट्वा तं युद्धदुर्मदम् जघानपञ्चभिर्बाणैः कर्णाकृष्टैः शिलाशितैः
दानवोऽपि शरान् देव्याश्चिच्छेदनिशीतैशरैः सप्तभिस्ताडयामास देवीं सिंहोपरिस्थितां सापि त्वं सापि तं दशभिस्तीक्ष्णैः स्वपीतैः सायकैखलं जघाणतच्चरांश्चित्वा जहास च मुहुर्मुहुः अर्धचन्द्रेण बाणेन चिच्छेद च शरासनं बाष्कलोऽपि गदां गृह्य देवीं हन्तुमुपाययो आगच्छन्तं गदापाणिं दानवं मदगर्वितं चण्डिका स्वगदापातैः पातयामास भूतले बाष्कलपतितो भूमो मुहूर्ताधुत्थितः पुनः चिक्षेप च गदां सोऽपि चण्डिकां चण्डविक्रमः तमागच्छन्तमालोक्य देवी शूलेन वक्षसि जघान बाष्कलं क्रुद्धा वपात च ममारसः पतिते बाष्कले सैन्यं भग्नं तस्य दुरात्मनः जयेति च मुदा देवाश्चुक्रुशोर्गगणे स्थिताः तस्मिंश निगसे निहते दैत्ये दुर्मुखोति बलान्वितः आजगामरणे देवीं क्रोधसंरक्तलोचनः तिष्ठतिष्ठा बले सोऽपि भाषमानः पुनः पुनः धनुर्बाणधर श्रीमान् रतस्थकवचावृतः तमागच्छन्तमालोक्य देवी शङ्खमवदयत् कोपयन्ते दानवं तं जाघोषञ्च चकारः सोऽपि बाणान् मुमोचाशु तीक्ष्णानाशीविशोपमान् स्वबाणैस्तान् महामाया चिच्छेद च ननाद च तयो परस्परं युद्धं बभूव तुमूलं नृप बाणशक्तिगदाघातैर्मुसलैस्तोमरैस्तथा रणभूमौ तदा जाता रुधिरौघवहा नदी